हरि विष्णु स्तोत्र ॐ विष्णुपञ्जरकं दिव्यं सर्वदुष्टनिवारणं उग्रतेजो महावीर्यं सर्वशत्रो निकृन्तनं त्रिपुरन्दहमानस्य रस्य ब्रह्मणोदितं तदहं सम्प्रवक्ष्यामि आत्मरक्षाकरं नृणां पादो रक्षतु गोविन्दो जङ्घ्य चैव त्रिविक्रमः ऊरुमे केशवाः पातु कटिं चैव जनार्दनः नाभिं चैव पातु गुह्यं चैव तु वामनः उदरं पद्मनाभ पृष्टं चैव तु माधवः वामपार्श्व तथा विष्णुर्दक्षिणं मधुसूदनः बाहुवै वासुदेवश्च हृदि दामोदरस्तथा कण्ठं रक्षतु वाराह कृष्णश्च मुखमण्डलं माधवः कर्णमूले तु ऋषिकेशश्च नासिके नेत्रो नारायणो रक्षे ललाटं गरुडध्वजः कपोलौकेशवो रक्षे वैकुण्ठः सर्वतो दिशं श्रीवत्सङ्कश्च सर्वेषाम् अङ्गणं रक्षको भवेत् पूर्वस्यां पुण्डरीकाक्ष अग्नेयं श्रीधरस्तथा दक्षिणे नारसिंहश्च नैरत्यां माधवतु पुरुषोत्तमो मे वारुण्यां वायव्यां च जनार्दनः गदाधरस्तु कौवेर्या मीशान्यां पातु केशवः आकाशे च गदा पातु पाताले च सुदर्शनं सन्नद्ध सर्वदात्रेषु प्रविष्टो विष्णुपन्म विष्णुपरविष्टोऽहं विचरामि महीतले